गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम नारायण नारायण नारायण। ह्यः यावदो कश्चन विषयं कमपि विषयमधिकृत्य विचारः अनुवर्तमानः आसीत्। अभेदत्वं सत् चित् आनंद त्रयाणां न तो त्रयः न ते गुणाः किन्तु आत्मनः स्वरूपभूता एव। आत्मनः स्वरूपभूताः एते तर्हि स्वरूपं चेत् एकमेव भवति। तर्हि त्रित्वेन कथं वर्ण्यते? सत्वं चित्वम् आनन्दत्वं पूर्णत्वमिति पृथक् कथं वर्ण्यते इत्युक्ते सत् चित् आनन्दाः न ते शब्दाः गुणबोधकाः गुणवाचकाः किन्तु अन्य अध्यारोपित अंश निषेधकाः। सत्यं किं निषेधति? अभावं निषेधति। अल्प किमुच्यते अल्पसत्वं निषेधति। अल्पसत्वं निषेधति, अभावं निषेधति। एवं तात्कालिक सत्वं निषेधति। तत् सतसिद्धसत्वं सत्वस्य उपदेशाय अवशिष्टम् अध्यारोपित अंशं निषेधति। चैतन्यं तज्जडं निषेधति, जडत्वं निषेधति। पूर्णं तु परिच्छेदं दुःखं निषेधति। केवलं निषेधमूलकमेव तत् ब्रह्म सूचयति, किन्तु ब्रह्म शब्देन न उच्यते। उच्यते इत्युक्ते इट् डजंट इंडिकेट। इंडिकेट इत्युक्ते इट् डजंट डिनोट। न तु शब्दार्थः। शब्दस्य अर्थो न भवति, किन्तु अध्यारोपितस्य अपवादमेव करोति। यत् सत् तदेव चित्, यत् चित् तदेव पूर्णं। तेन त्रयो गुणाः, त्रयो अंशाः, त्रीणि मुखानि न भवन्ति, त्री आस्पेक्ट्स् न भवन्ति। त्री अंशाः, त्रीणि मुखानि अथवा त्रयो अवयवाः न भवन्ति। सत् चित् आनन्दः। सत् चितोः सम्बन्धः कः? सतः अंशः किं चित्? चितः अंशो वा अवयवो वा मुखो वा रूपान्तरं वा कार्यकारणसम्बन्धो वा सच्चितोः कः सम्बन्धः? सत् चित् एकैव सत्शब्देन चित्शब्देन उच्यते। एकैव उच्यते, एकमेव ब्रह्म सत्शब्देन चित्शब्देन उच्यते। तर्हि शब्दवेद्यं किमित्य न तु शब्दवाच्यमपि न भवति। शब्दवाच्यत्वं नास्ति। शब्दवाच्यमित्युक्ते गुणं भवति। शब्दवाच्यस्तु गुणं भवति। अतएव अध्यारोपितस्य अपवाद एव, न तु शब्दस्य वाच्यम्। अतएव यत् सत्शब्देन सूच्यते, यत् सत्शब्देन अभावं निषिध्य अभावम् अपोद्य यत् सत्शब्देन उच्यते तदेव जडत्वं निषिध्य चिन्मात्रेण उच्यते। सत्शब्दस्य यो अर्थः स एव अर्थः चित्शब्देनापि भवति। कथं भवति? सत्शब्दः एकम् अंशम् अपवदति, चित्शब्दः अन्यम् अंशम् अपवदति। अपोद्य अंशे एव भेदः। अपोद्यमान अंशे भेदः, किन्तु अपोद्य यो अवशिष्ट अंशः अपवादादनन्तरं यद् अवशिष्यते, यत् तत्र तिष्ठति, विद्यमानस्वरूपे भेदो नास्ति। विद्यमानस्वरूपे भेदो नास्ति। अभावं निषिध्य यत् सदुच्यते, जडं निषिध्य तदेव उच्यते। जडस्य निषेधेन वा, अभावस्य निषेधेन वा, परिच्छेदस्य निषेधेन वा, सर्वविधनिषेधेन यत् सूच्यते तदेकमेव। तत्र अंशभेदो नास्ति। जडत्वनिषेधेन चिदंशः चित् इति अंशो न भवति।
सत् इति अंशो न भवति, सदंशः अन्यः चिदंशः अन्यः न भवति। विविध अध्यारोपित अंशानाम् अपवादेन यत् मूलस्वरूपं स्वरूपं सूच्यते तत् स्वरूपे एकत्वमेव अस्ति, स्वरूपे भेदो नास्ति। स्वरूपे अंशांशि भावः, अवयव अवयवी भावः, विविध मुखत्वं नास्ति। विविध मुखानि न सन्ति तत्र। विविध मुखानि इत्युक्ते विविध अंशाः, विविध अवयवाः, वेरियस् आस्पेक्ट्स् नास्ति। सर्वमपि एकरूपम् अखण्डमेव। यथा आकाशः, आकाशः सि घटाकाशः अथवा किमुच्यते मठाकाशः, किमपि अन्यः कः, घटाकाशः, मठाकाशः। मठ इत्युक्ते गृहाकाशः अथवा किमपि ग्रामाकाशः। अत्र घटं निषिध्य यो आकाशः सूच्यते, लक्ष्यते, सूच्यते इत्युक्ते लक्ष्यते। घटं निषिध्य यो आकाशः लक्ष्यते, स एव आकाशः मठं निषिध्यापि, स एव आकाशः ग्रामं निषिध्यापि। सी निषेध्यमान अंशे भेदे सत्यपि लक्ष्यमान स्वरूपभूत आकाशः तु एक एव। आकाशे सी घटे अपनीते सति यो अनंत आकाशः अवशिष्यते। मठमित्युक्ते गृहं। सो सन्यासिविरुक्तत्वात् मठः उच्यते, गृहस्थैरुच्यते चेत् गृहम् उच्यते, किन्तु एक एव। तत्र प्रकोष्ठः, तर्हि प्रकोष्ठे अपनीते सति स एव अखण्डाकाशः, स एव किमुच्यते अखण्डाकाशः अवशिष्यते। अथवा ग्रामे अपनीते सति, नगरे अपनीते सति यो आकाशः अवशिष्यते, सर्वेषाम् अपवादेन लक्ष्यमाणः आकाशः एक एव। ಇದು ಅಂದರೆ ನಾನು ಇಷ್ಟಿಷ್ಟು ಬಗೆ ಏಕೆ ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಅಂದರೆ, ಎಲ್ಲವೂ ಮಾತುಗಳಾಗುತ್ತವೆ, ಶಬ್ದ ಮಾತ್ರಂ ಭವತಿ। अतएव शब्दं न किन्तु अनुभवे तस्य अर्थः सूक्ष्मो भवति। तत्सूक्ष्मार्थस्य अवगमाय एवं विविधशब्दैः स्पष्टार्थाय उच्यते। नो चेत् जनाः ओ को भेदः, तथा उक्ते सति एवम् उक्ते सति अर्थः एकः एव इति वदन्ति। एक एव न भवति, तत्र सूक्ष्मभेदो अस्ति। गुणः अथवा गुणो वा विवेकानन्दस्वामिभिः तथैव उच्यते। शंकराचार्याः एवं वदन्ति विवेकानन्दाः। शंकराचार्याः ब्रह्मणि गुणाः न सन्ति इति वदन्ति। अवर आक्षेपं कुर्वन्ति एवं। तेषाम् आक्षेपं पूर्णं वदामि। Shankaracharya says that there are no qualities in Brahman, but Upanishad says there are only 3 qualities, not other qualities. Shankaracharya says no qualities at all. Shankaracharya says sarvatha no qualities. सर्वथा गुणरहितं ब्रह्म इति शंकराचार्यः आतिष्ठते, किन्तु श्रुतिः तत्र सच्चित् आनन्दः इति गुणत्रयमस्ति, अवशिष्टगुणाः न सन्ति, किन्तु गुणत्रयं तु अस्त्येव इति उपनिषत् वदति इति ವಿವೇಕಾನಂದ ಮಾತು. ಏನು ಹೇಳಬೇಕಪ್ಪ ಅಂದರೆ, ಆ ಮೂರನ್ನವರು ಗುಣಗಳಾಗಿ ತಗೊಂಡರು. तान्त्रीन् गुणान् अमन्यता विवेकानन्दः। तेषां ग्रन्थे अस्ति, असकृत् पठितं मया। किन्तु अत एव गुणरहितः इत्युक्ते गुणरहितः उच्यते, पुनरपि सच्चित् ब्रह्म उच्यते, सच्चिदानन्दम् उच्यते। कथं विरोधः नास्ति? किं विरोधः नास्ति इति अवगमाय एतावद् विस्तरेण सर्वं प्रतिपादितं। गुणो नास्ति, यः कश्चनोऽपि गुणः नास्ति, सर्वथा गुणरहितः, तथापि गुणवदिव ब्रह्म क्वचित् प्रतिपाद्यते उपनिषत्सु। यथा सत् चित् आनन्दादयः गुणाः न भवन्ति किं? भाष्यकारैरुच्यते न ते गुणाः, तर्हि किं ते अध्यारोपितानाम् अपवादरूपा एव। अस्तु नाम अध्यारोपिताम् अपवादश्चेत् अपोद्य च भवति, अपवादानन्तरमपि त्रयो भवति न। त्रयाणाम् अपवादेन एक एव सूच्यते। अभावस्य अपवादेन यत् लक्ष्यते तत् जडस्य अपवादेन तदेव लक्ष्यते।
परिच्छेदस्य परिच्छिन्नस्य दुःखस्य अपवादेनापि तदेव लक्ष्यते। अत एव लक्ष्यमाणस्वरूपं तु एकभूतमेव, तत्र भेदो नास्ति। यथा आकाशस्य दृष्टान्तः मया दत्तः, आकाशः एकरूप एव, तत्र अपोद्यमान अध्यस्थ अंशः भिन्नः। कदाचित् यथा आत्मन्यपि कदाचित् देहाध्यासः अपोद्यते, कदाचित् इन्द्रियाध्यासः, कदाचित् मनसः अध्यासः। एवं देहाध्यासेन यो आत्मा अवशिष्यते स एव आत्मा इन्द्रियाणाम् अपवादेन, मनसः अपवादेन, विविध उपादीनाम् अपवादेन लक्ष्यमाण आत्मा सच्चिदानन्दस्तु एक एव, एक एव। अत एव तस्मिन् आत्मनि अनेक अंशत्वं नास्ति, अनेक मुखत्वम्, अनेक अंशत्वम्, अनेक अवयवत्वं नास्ति। घनरूपमस्ति, एकं घनमेव। घनमित्युक्ते अवयवरहितम् एकरूपमेव। व्याख्यानकारैः इदमेव सजातीय विजातीय स्वगतभेदरहितम् इति वदन्ति, भेदत्रयरहितम् इति वदन्ति। अयं भेदत्रयराहित्यमिति भाष्यकारेण न प्रयुज्यते, शब्दमात्रं वदामि। एवं भेदत्रयरहितम् इत्युक्ते न दोषः। सि अत्र पश्य, यद्यपि भाष्यकारैः ईदृशः वचोयुक्तिः, అంటే దిస్ కైండ్ ఆఫ్ ఫ్రేజ్ యద్యపి భాష్యకారైర్న ప్రయుక్తः, యద్యపి వ్యాఖ్యానకారైరేవ ఉక్తः, తత్ర న వయం విరోధం కుర్మः। కేచన మన్యంతే యద్యద్ వ్యాఖ్యానకారైరుచ్యతే తత్సర్వం విరుణద్ది సచ్చిదానందేంద్ర స్వామి ఇతి। వ్యాఖ్యానకారైः యద్యదుచ్యతే తస్య సర్వస్య విరోధం కుర్వంతి ఇతి। సర్వస్య విరోధం న కుర్వంతి। అత్ర పశ్య, भेदत्रयरहितं विजातीय सजातीय स्वगत भेदरहितम् अति उत्तमः प्रयोगः। दिस एक्सप्रेशन इज वेरी गुड। यद्यपि भाष्ये सुरेश्वर वचने गौडपाद रचनासु नास्ति, तथापि अंगीकुर्मः इत्युक्ते द एक्सप्रेशन इज ब्यूटिफुल। एक्सप्रेशन ತುಂಬ ಚೆನ್ನಾಗಿದೆ। ಸೊ ವಿ ಆರ್ ನಾಟ್ ಅಗೇನೆಸ್ಟ್ ಯಾವ ಎಕ್ಸ್ಪ್ರೆಷನ್ ಅಂದರೆ ಯಾವ ವಚೋಯುಕ್ತಿ ಯುಕ್ತ್ಯನುಸಾರಿ ಅನುಭವಾನುಸಾರಿ ಶ್ರುತ್ಯನುಸಾರಿ ಭಾಷ್ಯಾನುಸಾರಿ अस्ति। यद्यपि भाष्येन नोक्तम् उपनिषदा नोक्तं सुरेश्वरेण नोक्तं तथापि वयं सहर्षम् अङ्गीकुर्मः, समोदम् अङ्गीकुर्मः। कुतः? अनुभवानुगुणत्वात् तत्त्वस्वरूपनिरूपणे प्रतिपादने अत्युपयोगित्वात्, बहुपयोगित्वात् तदपि किमुच्यते आदीयते। आदीयते इत्युक्ते आदानम् इत्युक्ते स्वीकारः। आद्रियते यस्, तदपि आद्रियते, न तस्य विरोधं कुर्मः। ಅದು ಸ್ವಾಮಿಭಿः क्वचित् स्वगतभेदम् इत्यादिकं क्वचित् उच्यते। यद्यपि बहुत्र नोच्यते किन्तु क्वचित् उच्यते, तेन न दोषः। एवं सच्चित्स्वरूपं सच्चिदानन्दस्वरूपं गुणभेदः अत्र, अथवा यथा विज्ञानवान् मायावी निरुपादानः, मायावी निरुपादानः, अत्र उपादानम् अधिकृत्य विचारः क्रियते। तत्र ब्रह्म जगत् सृजति, सृष्टेः पूर्वम् एक एव आसीत् इति उच्यते। एक एव आसीत् इत्युक्ते आत्मनो भिन्नं न किञ्चिदस्ति। तर्हि ते मन्यन्ते आत्मनो भिन्नं न किञ्चिदस्ति अस्ति इति एकत्वे तात्पर्यं। तर्हि अन्ये कथं व्याचक्षते? अन्ये इत्युक्ते अद्वैतेतरे कथं व्याचक्षते? एक एव आत्मा इत्युक्ते सत्यम्। एक आत्मा सृजति इत्युक्ते ते निमित्तकारणं ब्रह्म सृजति, ततः पृथक् उपादानकारणं प्रकृति अथवा लक्ष्मी अस्ति, विष्णोः लक्ष्मी अस्ति। तर्हि एक एव ब्रह्म इत्युच्यते इत्युक्ते किं वदन्ति न स्मरामि अहं। तदपि ब्रह्म अधीनत्वात् स्वतन्त्रं ब्रह्म एकमेव, अत एव एकेन इति। अत्र स्वतन्त्रम् एकमस्ति, परतन्त्राणि बहूनि भवेयुः इति अस्ति किम् उपनिषदि? तेषां पक्षः एक एव अस्ति इत्युक्ते स्वतन्त्रः एक एव अस्ति, परतन्त्रः प्रकृति कर्म जीवाः अन्येपि बहवः सन्ति।
सृष्टेः पूर्वम् अन्येपि बहवः सन्ति, ते अपि सन्ति, किन्तु एते सर्वे ईश्वरपराधीनाः। स्वतन्त्रस्तु ईश्वरः एक एव। अत एव ईश्वरः एक एव आसीत् इत्युक्ते स्वतन्त्रः इति शब्दः योजनीयः इति स्वतन्त्रशब्दम् अध्याहृत्य ते व्याचक्षते। वयं किमपि अध्यारोपं किमपि अध्याहारम् अकृत्वा, अध्याहारमित्युक्ते तत्र अविद्यमानस्य शब्दस्य योजनं व्याख्यातृपक्षात् व्याख्यातृणा अविद्यमानपदस्य योजनम् अथवा इति अध्याहार ಅಂದರೆ ಆ್ಯಡಿಂಗ್ ಎ ನ್ಯೂ ವರ್ಡ್ ಎಂದರ್ಥ. अध्याहारः ते एवम् अध्याहारं कृत्वा मन्त्रं व्याचक्षते. तत्र किं भवति अनेन? श्रुतस्य परित्यागः अश्रुतस्य कल्पना, श्रुतपरित्यागः अश्रुतकल्पना भवति, अविद्यमानस्य कल्पना भवति. तत्र स्वतन्त्रः परतन्त्रः न किञ्चिदस्ति नान्यत् किञ्चन मिषदित्युक्तं. कदाचित् ब्रह्म एकमेव अस्ति इत्युक्ते अलं स्यात्, इत्युक्तेनैव अलं. अलं शब्दः तृतीयया सङ्गच्छते, तृतीया विभक्त्या. अत एव इत्युक्तेन अलम्, इत्युक्तेन अलम् इति वक्तव्यम्. इति कथनेन अलम्. ब्रह्म एक एव आसीदिति. अन्यन्नासीत् पुनः किमर्थं वक्तव्यम्? अत्र पश्य, कदाचित् स एकः एव अस्ति, एक एव तत्सृज. अन्यमुदाहरणं ददामि. तत्र सहस्ररूप्यकाणि सन्ति, ततो अधिकं नास्ति. सहस्ररूप्यकाण्येव अस्ति इति कथनेन ततो अधिकं नास्ति इति, ततः अतिरिक्तस्य निषेधः तेनैव सिद्ध्यति. पुनः किमर्थम् अतिरिक्तस्य निषेधः? अतिरिक्तं किमर्थं निषिध्यते इत्युक्ते एकः एव अस्ति इत्युक्ते सहस्रात् किञ्चित् एकद्वा अथवा द्वित्रा रूप्यकाणि अधिकानि भवेयुः. तेषाम् अल्पत्वात् न परिगण्यते, मुख्यतया सहस्रमस्ति इति एवम् अर्थः स्यात्. अत एव अन्ये सर्वथा न सन्ति इति कथनाय अन्यस्यापि निषेधः क्रियते. अल्लवे अत्र एक एव अस्ति, नान्यत् किञ्चन मिषत्. नान्यत् किञ्चन मिषदिति एक एव अस्ति इत्युक्तेनैव स अर्थः सिद्ध्यति. एकेनैव स किमुच्यते, ब्रह्म एक एव आसीदित्यनेनैव सिद्ध्यति. ततो अतिरिक्तं नास्ति इति पुनरुक्तिर्न भवति किम्? व्यर्था पुनरुक्तिः. ब्रह्म एक एव आसीदिति कथनेन ब्रह्मणः एकत्वम् अखण्डत्वम् अद्वितीयत्वं सिद्ध्यति. अन्यत् किञ्चित् नास्ति इति किमर्थमुच्यते? किमर्थमुच्यते चेत्, किमर्थमुच्यते इति चेत् इति पृष्टे इति चेत् तस्य तात्पर्यमस्ति. कुतः इति चेत् एकः एव अस्ति इत्युक्ते प्रधानः एकः अस्ति, अन्येपि तदधीनाः भवेयुः इति मन्येरन्. दे मैट् थिङ्क् इति मन्येरन्. कदाचित् मन्येरन्, जातु मन्येरन् कदाचित् मन्येरन् అంటే मैट् थिङ्क्, ಹಾಗೆ ತಿಳ್ಕೊಂಡಬಹುದು. अतः तन्निवारणाय तन्निषेधाय उच्यते नान्यत् किञ्चन. स्वतन्त्रं वा परतन्त्रं वा नान्यत् किञ्चिदस्ति, एक एव अस्ति इति. पश्य, अत एव तेषाम् अद्वैतेतरेणां पक्षस्य अत्र अवकाशो नास्ति. अल्लवे अयं विचारः, उपनिषद् विचार ಹೀಗೆ ಮಾಡಬೇಕಾಗ್ತದೆ. नो चेत् ते एवं गृह्णन्ति, ब्रह्म एक एव अस्ति इत्युक्ते तर्हि नान्यत् किञ्चन. पराधीनं प्रकृतिर्वा लक्ष्मी अथवा प्रकृति अस्ति चेत् पराधीनं, प्रकृतिरपि पराधीनं विहाय स्वतन्त्रमिति वक्तव्यमासीत्. किन्तु नान्यत् किञ्चन मिषत् इति अवोचत्. तस्य भाष्यकारः मिषत् न केवलं मिषत् अनिमिषत्, अन्यत् चेतनं वा जडं वा नासीदेव सर्वथा. चेतनं वा जडं वा इत्येव भाष्यकारैरुक्तं. परमात्मानं विहाय
अन्यत् किञ्चित् चेतनं वा जडं वा न किञ्चिदासीत् इति भाष्यकारैरुच्यते। किन्तु अस्माभिः इतोपि किञ्चित् योजनीयं। चेतनं वा जडं वा स्वतन्त्रं वा परतन्त्रं वा न किञ्चिदासीदिति अस्माभिर्योजनीयं। पूर्वकाले नासीत्, भाष्यकाराणां काले अन्यत् किमपि आसीदिति। नो सि अन्यत् किमपि नासीदिति उक्ते पूर्वकाले भाष्यकारेण सर्वैरङ्गीकृतं। किन्तु अनन्तरकाले द्वैतिविशिष्टाद्वैतिरुच्यते अन्यन्नास्ति इत्युक्ते अन्यं स्वतन्त्रं नास्ति इत्येव तात्पर्यं। किन्तु ब्रह्म अधीनस्य प्रसङ्गो नास्ति। ब्रह्म अधीनमस्ति, ब्रह्मणः सकाशात् स्वतन्त्रतया नासीदित्येव उच्यते। भाष्यकार शङ्कराचार्यैरपि तथैव उच्यते। स्वतन्त्रेण अवस्थानं निषिध्यते, किन्तु अधीनतया अवस्थानस्य निषेधो नास्ति इति अस्माभिर्वक्तव्यं। स्वतन्त्रं वा परतन्त्रं वा, परतन्त्रम् इत्युक्ते ईश्वराधीनं वा, ईश्वराधीनं वा ईश्वरात् स्वतन्त्रं वा न किञ्चिदासीत्, ब्रह्ममात्रमासीत् इति स्पष्टतया वक्तव्यम् अल्लवे। अत एव नान्यत् किञ्चन इति अवोचत्। तत् नान्यत् किञ्चन इत्यस्य वाक्यस्य तात्पर्यं सर्वथा एकत्वं। सर्वथा एकत्वम् इत्युक्ते स्वतन्त्रेण एकः, परतन्त्राः बहवो भवेयुः इति नार्थः। एवम् एकस्य गौणत्वम् आपद्यते। तेषां व्याख्यानेन द्वैतिनां द्वैतादीनां व्याख्यानेन किं भवति, तत्र सृष्टेः पूर्वं यदि एकः उच्यते तद् एकस्य गौणत्वम् आपद्यते। गौणत्वप्रसङ्गो भवति, न तु मुख्यार्थेन गृहीतो भवति। मुख्यार्थेन गृहीतो न भवति, गौणत्वं प्रसज्यते। कथं गौणत्वं? स्वतन्त्रः एव एकः, एकत्वं स्वतन्त्र एकः एव, तदधीनानां बहूनाम् अस्तित्वमस्ति। ಅಂದ್ರೆ ಏನಾಗ್ತದೆ, ಅತ್ರ ಏಕಃ ಕೀದೃಶಃ ಏಕಃ ಇತ್ಯ ಗೌಣ ಏಕಃ, ನ ತು ಅಖಂಡೈಕಃ ಘನೈಕಃ। अस्माभिरुच्यते अखण्डैकत्वं घनैकत्वं, न तु तत्र अंशांशिभावराहित्येन, अंशांशिभावरहिततया, अंशांशिभावराहित्येन एकत्वम्। अंशांशिभावराहित्यमित्युक्ते एकरूपत्वं, प्रज्ञानघनत्वं, चैतन्यघनत्वं, सद्घनः, चिद्घनः, आनन्दघनः। घन इत्युक्ते तत्र भेदो नास्ति। अत्र पश्य, कच्चित् घनः इत्युक्ते वदामि, प्रकाशं पश्य, दीपप्रकाशो वा सूर्यस्य प्रकाशो वा यस्य कस्यच, दीपे प्रकाशः यादृशो अस्ति, स एव प्रकाशः दीपात् अपसृत्य, दूरमपसृत्य, यदा स प्रकाशः दीपज्वालातः, दीपशिखातः, शिखा जानासि, दीपज्वाला अथवा शिखातः दूरमपसरति, तत्र दूरे, किञ्चित् दूरे यो प्रकाशः अस्ति, स प्रकाशः दीपसमीपे विद्यमानप्रकाशः, तयोर्भेदो अस्ति न वा? कीदृशो भेदः? अत्र भेदः निबिडः अस्ति, घनः अस्ति, तत्र तु तथा न निबिडः, किमुच्यते, प्रसारितः अस्ति, प्रसारितत्वात् निबिडो नास्ति। एवं भेदः अस्ति। संवेर् थिक्कर् अंड् थिन्नर्, थिक्कर् थिन्नर् किमुच्यते संस्कृतेन वदामि, कुत्रचित् निबिडः, कुत्रचित् निबिडात् अन्यत् किं शब्दं न स्मरामि, प्रयोग अभावात् न स्मरामि, पुनः दृष्ट्वा वक्ष्यामि। विरल, सत्यं, विरल, करेक्ट्। एकत्र निबिडः, एकत्र विरलः, सत्यं, विरलः एव। विरलः मयैव प्रयुक्तः, पूर्वं विस्मृतम्। अस्तु, निबिडः एकत्र भवति, विरलः अन्यत्र भवति। एवं प्रकाशस्य, सूर्यप्रकाशः एकत्र निबिडः, अन्यत्र विरलः इत्येवं दृष्टान्तप्रयोगः। सूर्यप्रकाशः सूर्ये निबिडो अस्ति, सूर्यात् यदा प्रकाशः किरणानि, सूर्यस्य प्रकाशकिरणानि दूरम् अपसरन्ति,
तत्र दूरे क्वचित् दूरदेशे तत्रापि प्रकाशो अस्ति, किन्तु विरलः अस्ति, न तु तथा निबिडः यथा साक्षात् सूर्ये अस्ति। एवं रामानुजाचार्यः एवं दृष्टान्तं ददाति, सूर्यदृष्टान्तमेव ददाति। किन्तु अद्वैतिनः एकत्र निबिडः अन्यत्र विरलः इति भेदं न कुर्वन्ति। सर्वत्र एकरूपमेव, सर्वत्र एकरूपम् आकाशवत्। आकाशः एकत्र निबिडः एकत्र किमुच्यते विरलः अस्ति किम्? एकत्र निबिडः एकत्र अन्यत्र सरलः किमुच्यते विरलः इति। सर्वत्र एकरूपघन एव अयमद्वैतिनां पक्षः। अद्वैतः अवगमे अत्यन्त सूक्ष्मः, किञ्चित् कठिनश्च। अद्वैतः किञ्चित् अत्यन्त सूक्ष्मः, किञ्चित् कठिनश्च। अद्वैतं कठिनं, तस्य अवगमः एवं वक्तव्यं। तत् किं भवति? निबिडविरलभेदो नास्ति, सर्वत्र एकरूपः। अत एव आत्मैवासीत् नान्यत् किञ्चन। नान्यदित्युक्ते परतन्त्रं नास्ति, विरलोऽपि नास्ति। चैतन्यम् चैतन्यस्यैव अंशभेदः। ते मन्यन्ते अधीनभेदः, स्वतन्त्रः परतन्त्रः इति। तत्र स्वतन्त्रः एकः पदार्थः, परतन्त्रः एकः पदार्थः। परमात्मा स्वतन्त्रः, प्रकृतिः परतन्त्रः। एवम् उभौ स्तः, उभयोः सतोरपि, ಎರಡು ಇದ್ದರೂ उभयो सतोरपि, आल्दो देर् आर् टू इति, उभयो सतोरपि स्वतन्त्रस्तु एक एव। अत एव उपनिषत्तु स्वतन्त्रमेव वदति, परतन्त्रं न वदति इति। एवं स्वकीयकल्पनां कुर्वन्ति, किन्तु तेषां कल्पनायाः अत्र अवसरो नास्ति, अवकाशो नास्ति। तेषां कल्पनायाः अवकाशो नास्ति। रामानुज विशिष्टाद्वैतिभिरुच्यते, यद्यपि प्रकृतिः सर्वथा स्वतन्त्रा न भवति, परमात्मनः एव अंशभूतः। अंशः कथमित्युक्ते यथा अधुना उक्तम्, एकत्र निबिडः अन्यत्र विरलः इति। स प्रकृतिजीवौ परमात्मनः अंशभूतौ एव, किन्तु तस्यैव विरलरूपौ। परमात्मा निबिडरूपः, स एव विरलरूपः। पश्य, तदेव चैतन्यं, तदेव वाटर् यदा घनीभवति तत् किमुच्यते? हिमखण्डः उच्यते। जलं घनीभवति, घनीभूतं जलं हिमखण्डः उच्यते, द्रवीभूतं जलमुच्यते। पुनः इतोपि किमुच्यते? वायुभूतं किमुच्यते? भाष्पः उच्यते। तदेव जलं वायुभूतं चेत् भाष्पमुच्यते, द्रवीभूतं चेत् जलमुच्यते, घनीभूतं चेत् हिमखण्डः उच्यते। एवम् एकस्यैव जलस्य रूपभेदः। एवं जीवजगत् द्रवरूपे अथवा किञ्चित् रूपान्तरे भवतः मूलस्वरूपं तु एकं। मूलस्वरूपं जलं, जलस्य विविधरूपाणि सन्ति इति। एवम् अङ्गीकुर्वन्ति विशिष्टाद्वैतिनः। अद्वैतिनस्तु जीवजगत् व्यावहारिकदृष्ट्या परमात्मनः अंशभूता एव विशिष्टाद्वैतिवत् अङ्गीकुर्मः। यथा विशिष्टाद्वैतिभिरुच्यते जीवजगतौ, जीवजगती इति, जगत् इति नपुंसकलिङ्गं, जगज्जगती जगन्ति। अत एव जीवजगती तस्यैव अंशभेदः। अंश इत्युक्ते यथा अधुना उक्तं निबिडरूपं विरलरूपमिति, तथा रूपभेदः स्यात्। रूपभेदः अवयवभेदः, किन्तु शुद्ध पारमार्थिकस्वरूपे तत् व्यावहारिकदृष्ट्या तत् सत्यमेव, किन्तु पारमार्थिकस्वरूपे तथा नास्ति। जीवब्रह्मणोर्भेदः, जगद्ब्रह्मणोर्भेदो नास्ति। जगत् तस्यैव परमात्मनः सच्चिदानन्दरूपत्वात् चैतन्यस्य निबिडचैतन्यं विरलचैतन्यम् इति भेदो नास्ति। पूर्णम् आनन्दः, आनन्दस्य निबिडानन्दः, विरलानन्दः इति भेदो नास्ति।
सद्रूपस्य निबिडसद्रूपता निबिडसत्ता विरलसत्ता इति सत्तायां भेदो नास्ति। सत्तायां भेदो नास्ति, चैतन्यभेदो नास्ति, पूर्णत्वेपि भेदो नास्ति। अथवा सच्चिदंशोऽपि तथा सत् इति निबिडस्य अर्थः, चित् इति विरलस्य अर्थः, अथवा आनन्दः इति इतोपि विरलस्य अंशः इति तथा नास्ति। सच्चित् भेदः यथा एकस्यैव जलस्य एवं न स्तः इति अन्यदुदाहरणं ददामि। यथा एकस्यैव जलस्य घनरूपश्चेत् हिमखण्डः, द्रवरूपश्चेत् एवं भवति, अथवा बाष्परूपः। एवं सच्चिदानन्दं घनरूप द्रवरूप बाष्परूपवत् एकस्यैव जलस्य रूपत्रयम् अवस्थात्रयम् इति नास्ति। सत् चित् आनन्दाः ब्रह्मणः एकस्य ब्रह्मणैव अवस्थात्रयं न भवतः। अत्र हिमघनरूपं द्रवरूपं किञ्चित् वायुरूपं, घनरूपं द्रवरूपं वायुरूपम्, अत्र त्रीणि रूपाणि तिस्रः अवस्थाः भवन्ति एकस्यैव जलस्य। तथा सच्चिदानन्दाः ब्रह्मणः अवस्थाः न भवन्ति। किन्तु यत् सत् तदेव चित्, सत्तया हि चित् चित्तया ह्यहम् इति रमणमहर्षि अपि वदति। सदैव सद्रूपेणैव चित् चिद्रूपेणैव सत्। कुत इत्युक्ते सद्विहाय चिन्नास्ति चिद्विहाय सन्नास्ति एवं वदन्ति, स्पष्टं वदन्ति। सद्विहाय चिन्नास्ति चिद्विहाय सन्नास्ति, सर्वमपि एकमेव। एवं सदैव चित् चिदेव सत् चिदेव आनन्दः। अत एव अवस्थाभेदो वा तस्य निबिड विरल इति कथनभेदो वा नास्ति। यं कमपि पदार्थं गृहाण तत्र भेदो भवत्येव। यथा जलस्य निबिडत्वं विरलत्वम् अस्ति, तथैव बहु पदार्थानाम् अन्येषामपि क्वचित् निबिडत्वं क्वचित् विरलत्वं भवेत्। किन्तु ब्रह्मणः तथा निबिडत्वं विरलत्वं न भवति। कुतः? निबिडत्वं विरलत्वं कुतो न भवति? अत्र सैन्स् माध्यमेन वक्तुं शक्यते। ಇದಕ್ಕೆ ನೋಡಿ, ಇದು ಆದೌ ಕನ್ನಡ ಭಾಷಾಯಾಂ ವದ ಅಥವಾ ಸಂಸ್ಕೃತೆ ವದಾಮಿ। ನಿಬಿಡ ವಿರಲಯೋರ್ भेदः केन प्रमाणेन ज्ञायते गम्यते? केन प्रमाणेन, आन् वाट् बेसिस्? केन प्रमाणेन अथवा केन आधारेण तदवगम्यते? तदन्तर्गत ये सूक्ष्म अणवः सन्ति, तदन्तर्गतः सूक्ष्म अणवः यदा अतिसमीपे भवतः, मध्ये अवकाशो नास्ति, अवकाश इत्युक्ते स्पेस्, यदा अणवः परमाणवः अतिसमीपतया तिष्ठन्ति तत् निबिडो भवति। यदा परमाणवः परस्परं दूरं गच्छतः मध्ये किञ्चित् आकाशो भवति, तदा विरलाः उच्यन्ते। एवमेव खलु। किमुच्यते? सूत्राणि, वस्त्रस्य सूत्राणि, तन्तवः। वस्त्रे तन्तवः यदा अतिसमीपतया भवन्ति तत् निबिडवस्त्रमुच्यते। यदा तत्तन्तवः किञ्चित् दूरं अपगच्छतः, दूरेण परस्परं दूरेण तिष्ठन्ति, तदा किञ्चित् उच्यते, किमुच्यते? तत् विरलाः इति उच्यते। अत एव निबिडविरलयोः कारणं किम् इत्युक्ते तद्घटकानां तत् घटक इत्युक्ते इंटर्नल एलिमेंट्स के तद् अंतर्गत घटकाः, अंतर्गत अंशाः इत्यर्थः। अंतर्गत अवयवाः तत् एलिमेंट्स यथा यदि समीपम् आगच्छन्ति अथवा किञ्चित् दूरे तिष्ठन्ति, तदाश्रित्य एवं निबिडत्वं वा विरलत्वं वा उच्यते। केन आधारेण निबिडत्वं विरलत्वम् उच्यते? एवं कारणात्। किन्तु परमात्मनः अंशाभावात् इंटर्नल परमाणुस् एलिमेंट्स् न सन्ति, अंतर्गत घटकानि न सन्ति, अवयवाः न सन्ति। अत एव निबिडत्वं विरलत्वं न शक्यते भेदं कर्तुं। निबिडविरलभेदः कर्तुं न शक्यते। कुत इत्येतत् तदन्तर्गत परमाणवो न सन्ति, अंतर्गत भेदो नास्ति, अल्लवे? आधुनिक सैन्स् अपि एवमेव वदति। ಆಧುನಿಕ ಸೈನ್ಸ್ ಹೀಗೆ ಹೇಳ್ತದೆ, ಒಂದು ಥಿಕ್ ಇದೆ, ಒಂದು ಥಿನ್ ಇದೆ, ಒಂದು ಸಾಲಿಡ್ ಇದೆ, ಒಂದು ಲಿಕ್ವಿಡ್ ಇದೆ ಎನ್ನುವುದಕ್ಕೆ ವ್ಯತ್ಯಾಸಕ್ಕೆ ಕಾರಣವೇನು?
ಇಂಟರ್ನಲ್ ಕಾರಣ ಏನು? ಇದೇ ಕಾರಣ ಹೇಳ್ತದೆ. ಓಹೋ, ಇನ್ನೂ ಸೂಕ್ಷ್ಮವಾಗಿ ನೋಡ್ತೀವಿ. ಓಕೆ ಬಟ್ ಇದು ಮಾತ್ರ ನಮ್ಮ ಶಾಸ್ತ್ರ ಇಷ್ಟೇ ಹೇಳ್ತದೆ. ಅಂದರೆ ವಿ ಡಿಂಟ್ ಗೋ ಇಂಟು ಸಚ್ ಡೀಪರು, ಐ ಡೋಂಟ್ ನೋ. ಸೊ ಪರಮಾಣೂನಾಂ ಅತಿ ಸಮೀಪತೆಯ ವರ್ತಮಾನೇನ ನಿಬಿಡತ್ವಂ ಭವತಿ. ಯದಾ ಕಿಂಚಿತ್ ದೂರೆ ತಿಷ್ಟಂತಿ ಇಂಟರ್ನಲ್ ಮಧ್ಯ ಸ್ಪೇಸ್ ಭವತಿ ತದಾ ವಿರಲ ಭವಂತಿ. एवमेव. सो किन्तु अवयवभूत परमात्मनः निरवयवत्वात् अवयव अभावात् चैतन्यस्य अवयवाः कथं कर्तुं शक्यन्ते? चैतन्यस्य किमुच्यते? भङ्क्त्वा इत्युक्ते भञ्जनं कृत्वा चैतन्यस्य अल्पावयवाः कर्तुं शक्यन्ते? अल्पावयवाः कर्तुं न शक्यते. कथं? चैतन्यम् एकमेव चैतन्यम् अन्यं चैतन्यं कथं पश्यति? चैतन्यं जानाति किं? ज्ञाता एव चैतन्यं, ज्ञेयं तु चैतन्यं न भवति, ज्ञेयं तु जडं भवति. अत एव चैतन्ये अवयवाः अनुभवे न सन्ति. अनुभवे नास्ति, चैतन्यस्य अवयवत्वमेव नास्ति. चैतन्यस्य एकरूपत्वात्, अत एव चैतन्यस्य एकरूपत्वात् निबिडत्व किमुच्यते? निबिडत्व विरलत्व कृतभेदः. भेद बेस्ड अपॉन थिक्कर एंड थिन्नेस एंड थिकनेस. निबिडत्व विरलत्व कृतभेदः. कृत इत्युक्ते बेस्ड अपॉन दैट. भेदः न युज्यते, नास्ति, न वा शक्यते कर्तुं. कुतः? चैतन्यस्य एकरूपत्वात्, सदः एकरूपत्वात्, पूर्णस्य एकरूपत्वात् इति एवं. अत एव नान्यत् किंचन मिषत्. अन्यदित्युक्ते वस्तुतः एव एकरूपत्वम्. अन्यद् तर्हि अव्यक्तमुच्यते अद्वैतिभिः. ಈಗ ವಿಶಿಷ್ಟಾದ್ವೈತಿನಾಂ ಪಕ್ಷಃ ನಿರಾಕೃತಃ, ವಿಶಿಷ್ಟಾದ್ವೈತಿನಾಂ ದ್ವೈತಿನಾಂ ಅನ್ಯೇಷಾಂ ಸರ್ವೇಷಾಂ ಅದ್ವೈತೇತರೇಣಾಂ ಪಕ್ಷಃ ನಿರಾಕೃತಃ. ತರ್हि ಅದ್ವೈತಿನಾಂ ಪಕ್ಷಃ ಕಥಂ ಸಮರ್ಥ್ಯತೆ, ಕಥಂ ವ್ಯಾಖ್ಯಾಯತೆ? ಪಶ್ಯ, अद्वैतिनोपि अव्यक्तम् अङ्गीकुर्वन्ति. तर्हि अव्यक्तं चेत् परमात्मा अव्यक्तम् उभयमपि नास्ति किम्? अत्र व्याख्यानकाराः मन्यन्ते तत् अव्यक्तं यदुच्यते अव्यक्तस्य अनिर्वचनीयत्वात् ब्रह्मणः एकत्वमेव. अनिर्वचनीयम् इत्युक्ते अस्ति इति न शक्यते, नास्ति इति न शक्यते, सदसद्भ्याम् अनिर्वचनीयम्. अव्यक्तं ब्रह्मवदस्ति, ब्रह्मवन्नास्ति. अस्ति नास्ति इति, अस्ति वा नास्ति वा इति विभक्तुं न शक्यते, निर्वक्तुं न शक्यते. अत एव एकमेव अस्ति. अत्रापि दोषः एव आयाति. ब्रह्म एकमस्ति, ब्रह्मणः विहाय अन्यदपि अनिर्वचनीयमस्ति इति नोच्यते. अन्यस्य अध्यस्तत्वम् एव अङ्गीक्रियते. अन्यस्य अध्यस्तमित्युक्ते अध्यस्तस्य अधिष्ठानात् पृथक्त्वं न सिद्ध्यति. अध्यस्तमित्युक्ते को अर्थः? अध्यस्तमित्युक्ते को अर्थः? अध्यास इत्युक्ते अतिरिक्तम् इति न अर्थः. जनाः मन्यन्ते लौकिकाः, ओ तत् एक एव अस्ति, अन्यत्तु अध्यस्तमेव. अध्यस्तमित्युक्ते कल्पितमित्युक्ते मूलस्वरूपात् अतिरिक्तम् इति न अर्थः. मूलस्वरूपात् अतिरिक्तं वस्तु, अतिरिक्तपदार्थः इति नो अर्थः. तर्हि कल्पितमित्युक्ते अधिष्ठानात् अनन्यत्वम्. अधिष्ठानमेव अन्यशब्देन कल्प्यते. तदेव शब्दान्तरेण, तदेव नामान्तरेण उच्यते. अन्यनाम्ना तदेव ब्रह्म उच्यते. ब्रह्म अतिरिक्तं किमपि नास्ति इत्येव अर्थः. अध्यस्तं कल्पितम् इत्युक्ते बाह्यादानीय अध्यस्तमिति न अर्थः. यथा 10 संख्या अस्ति. 10 संख्या अतिरिक्तया, 10 संख्या कथनातिरिक्तया कदाचित् किमुच्यते? 6 चतुश्च उच्यते. 6 4. कति सन्ति जनाः? अत्र रामचन्द्रः कति वर्षाणि वनं गच्छति इत्युक्ते 14 वर्षाणि इति एकत्र उक्तं कैकेयिना.
तत्र वाल्मीकिना लिख्यते क्वचित् सप्त सप्त च वर्षाणि एकत्र उच्यते, सप्त सप्त च वर्षाणि, नवपञ्च च वर्षाणि अन्यत्र। दश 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 चतुर्दश वर्षाणां नवपञ्च सप्त सप्त इत्युक्ते ई सप्त सप्त नवपञ्च इति किम्? चतुर्दशस्यैव कल्पितं, कल्पना, चतुर्दशस्यैव कल्पना नवपञ्च इति, सप्त सप्त इति तस्यैव कल्पना, अयमेव अध्यारोपः। नवपञ्च इति चतुर्दशे अध्यारोप्यते। अध्यारोप इत्युक्ते द सेम् थिङ्ग् इमेजिन्ड् डिफरेण्ट्लि इत्यर्थः। ಅಂದರೆ अन्यथा कल्पितम्, इमेजिन्ड् डिफरेण्ट्लि, बट ड्यू टू इमेजिनेशन् मूलस्वरूपे भेदमायाति किम्? मूलस्वरूपे समयो अतीतः अल, मूलस्वरूपे भेदं नायाति। तस्यैव एकरूपत्वैव शब्दान्तरेण रूपान्तरेण उच्यते। अयं रूपान्तरं वस्तुतः एव कार्यं न भवति। रूपान्तरम् इत्युक्ते इट् इस् नाट् एन् अनदर् स्टेट्, वास्तविक अवस्था न भवति, कल्पितम् इति। रूपान्तरम् इत्युक्ते कल्पितं। सी चतुर्दश वर्षाणि नवपञ्च इत्युक्ते कल्पितसङ्ख्या एव, कल्पितसङ्ख्याभेदः, तेन चतुर्दशे भेदो न भवति। रूपान्तरम् इत्युक्ते जनरली वी टेक इट एज ए कार्यं, यथा कारणात् कार्यं जायते इति। कार्यमित्युक्ते यथा कार्यमित्युक्ते अनदर ಫಾರ್ಮ್ ಎಂದು ಹೇಳ್ತಾರೆ। ಫಾರ್ಮ್ ಅಂದರೆ ಮತ್ತೆ ಭೇದः ಆಗತः। ರೂಪಭೇದः ಆಕೃತಿಭೇದ ಇತ್ಯುಕ್ತೆ अत्र तु आकृतिभेदोपि अध्यस्थ आकृतिः कल्पित आकृतिः। अध्यस्थः कल्पितः इत्युक्ते मूलस्वरूपे भेदो नास्ति, कल्पितः कल्पनांशे एव कल्पनः, कल्पनादृष्ट्या कल्पितं वस्तुस्वरूपे भेदो नास्ति। यथा चतुर्दश अस्ति इत्युक्तम्, अनन्तरं नवपञ्च इत्युक्ते ओह चतुर्दशात् अतिरिक्तं नवपञ्च किं न, चतुर्दशस्यैव शब्दान्तरेण कथनं, वाङ्मात्रेण भेदः, तत्र भेदः अस्ति किं? चतुर्दश अस्ति इति अवगतं मया। अनन्तरं नवपञ्च इत्युक्ते नवपञ्च इति तस्यैव भिन्नशब्देन कथनं, वाचारम्भणम् इत्युच्यते। वाचारम्भणम् इत्युक्ते वाचारम्भणं नामधेयं मृत्तिकेत्येव सत्यम्, ಅಂದರೆ ಚತುರ್ದಶ एव सत्यं, चतुर्दशात् अतिरिक्तं नोच्यते, चतुर्दश एव भिन्नशब्दैरुच्यते। तर्हि भिन्नशब्दैरुच्यते चेत् भिन्नसङ्ख्यारूपेण उच्यते चेत् तत्र रूपभेदो भवति किम् इत्युक्ते नवपञ्च इत्युक्ते रूपभेदः कः? चतुर्दशे भेदो नास्ति, स भेदः कल्पितः। वाचारम्भणम् इत्युक्ते एवमेव, तदेव शब्दान्तरेण रूपान्तरेण उच्यते, तत् रूपमपि कल्पितत्वात् अतः एव अध्यस्थम् उच्यते। प्रकृतिः अव्यक्तं यदुच्यते अस्माभिः अद्वैतिभिः तत् ब्रह्मण्येव कल्पितत्वात्, कल्पितस्य अधिष्ठानात् अनतिरिक्तत्वात्, कल्पितस्य अध्यस्तस्य, कल्पितस्य अध्यस्तस्य मूलस्वरूपात् अधिष्ठानात् अनतिरिक्तत्वात्। यथा नवपञ्च इति कल्पनं चतुर्दशात् अतिरिक्तं न भवति। नवपञ्च वा ब्रूहि सप्त सप्त वा ब्रूयात्, सप्त सप्त वा ब्रूयात् नवपञ्च वा ब्रूयात्, तत् सर्वमपि चतुर्दश एव भवति। चतुर्दशात् किञ्चित् भेदो, किञ्चिदपि भेदो न भवति। चतुर्दशक्किंत ಒಂದು ಚೂರು ಭೇದವಾಯಿತಾ? ಭೇದ ಇಲ್ಲಪ್ಪ, ಕಥನ ಭೇದಃ ಏವ, ವಾಂಗ್ಮಾತ್ರ ಭೇದಃ, ಅತ ಏವ ವಾಚಾರಂಭಣಂ ವಿಕಾರಃ ನಾಮಧೇಯಂ ಇತಿ। ಛಾಂದೋಗ್ಯೋಪನಿಷದಿ ಉಚ್ಯತೆ ವಾಚಾರಂಭಣಮಿತಿ। वाचारम्भण शब्दम् अधिकृत्य पंडितैः तर्कशास्त्र भाषया विस्तरेण वर्ण्यते, किन्तु तर्कशास्त्र भाषया नावगम्यते। सामान्यजनाः यथा अवगच्छन्ति दृष्टान्तबलेन तथैव सामान्ययुक्त्या वक्तव्यम्। अत्र सामान्येन उक्तं चतुर्दशैव नवपञ्च उक्तं, तदैव सप्त सप्त इत्युक्तं। भेदो नास्ति, कथनमात्रभेदः, वस्तुस्वरूपे भेदो नास्ति, कथनमात्रभेदः। वाचारम्भणं विकारः, विकारः इत्युक्ते तत् अनदर रूपः, रूपान्तरं। रूपान्तरं तु शब्दमात्रः, शब्दमात्रः इत्युक्ते नाममात्रं, तत्र नामविहाय वस्तुतः विकारो नास्ति इत्यर्थः।
ಸಿ ವಾಚಾರಂಭಣಂ ವಿಕಾರಃ ಇತ್ಯುಕ್ತೆ ಆರಂಭಣಮಿತಿ ಇತ್ಯಸ್ಯ ಅರ್ಥಃ ಭಾಷ್ಯಕಾರೇಣ ಉಚ್ಯತೆ ಆಲಂಬನಂ ಇತಿ. ವಾಂಗ್ ಮಾತ್ರ ಆಲಂಬನಂ ವಿಕಾರಃ ವಸ್ತುತಃ ವಿಕಾರೋ ನಾಸ್ತಿ. ವಾಚಾರಂಭಣಂ ವಿಕಾರೋ ನಾಮಧೇಯ ಮಾತ್ರಂ ಮೃತ್ತಿಕೇತ್ಯೇವ ಸತ್ಯಂ. ಇತ್ಯದ ಬ್ರಹ್ಮ ಏಕಮೇವ ಸತ್ಯಂ ತತ್ರ ವಿಕಾರಃ ಬ್ರಹ್ಮಣಃ ರೂಪಾಂತರಂ ನಾಸ್ತಿ. ರೂಪಾಂತರಂ ಯದುಚ್ಯತೆ ವಿಕಾರಸ್ತು ತತ್ ಕಲ್ಪಿತಮೇವ. ಕಲ್ಪಿತಸ್ಯ ಮೂಲಾತ್ ಅಭಿನ್ನತ್ವಂ ಮೂಲಾತ್ ಅನತಿರಿಕ್ತತ್ವಂ ಇತಿ. ಏವಮಸ್ತು. ಅಗ್ರೆ ಗಚ್ಚಾಮः. ಯತ್ ಅವಗತ ಏವ ಅತ ಏವ ಏತದತಿರಿಕ್ತಂ ಈಗ ಅಧುನಾ ಅವಗಮ್ಯತೆ. ಅತ ಏವ ನಾವು ಮಾಯಾವಿ ನಿರುಪಾದಾನಃ ಆತ್ಮಾನಮೇವ ಆತ್ಮಾಂತರತ್ವೇನ ಅತ್ರ ಪಶ್ಯ. ಆತ್ಮಾನಮೇವ ಆತ್ಮಾಂತರತ್ವೇನ ಅಂದ್ರೀಗ ಇಲ್ಲಿ ಬಂತು ಮಯೋಕ್ತಃ ಅರ್ಥಃ ಅತ್ರ ಸಂಗಚ್ಯತೆ. ಆತ್ಮಾನಮೇವ ಆತ್ಮಾಂತರತ್ವೇನ ಅದು ಹೇಗೆ ಅಂದರೆ ಆಕಾಶೇನ ಗಚ್ಚಂತಮಿವ ನಿರ್ಮಿಮೀತೆ. ನೋಡಿ, ಆಕಾಶದಲ್ಲಿ ಹೋಗುತ್ತಿರುವ ಹಾಗೆ ನಿರ್ಮಾಣ ಮಾಡ್ತಾನೆ. ಆತ್ಮಾನಮೇವ ಆತ್ಮಾಂತರತ್ವೇನ, ತನ್ನನ್ನೇ ಇನ್ನೊಂದು ತನ್ನಾಗಿ. ಅಂದರೆ ವಾಂಗ್ಮಾತ್ರೇಣ ಭೇದ ವಸ್ತುತೋ ಭೇದೋ ನಾಸ್ತಿ. ಯಥಾ ನಟಃ ಪಾತ್ರಂ ಧಾರಯತಿ. ನಟಂ ಪಾತ್ರಂ ತತ್ರ ಕಿಮಪಿ ನಾಸ್ತಿ, ತತ್ ನಟೆ ಏವ ಅಂತರ್ಭವತಿ. ಪಾತ್ರಂ ನಟಾದ್ ಅತಿರಿಚ್ಯ ಭವತಿ ಕಿಂ, ಪಾತ್ರೆ ಏವ ಅಂತರ್ಭವತಿ. ವಾಂಗ್ಮಾತ್ರೇಣ ಕಲ್ಪನಾ ಮಾತ್ರಂ ಕ್ರಿಯತೆ. ಕಲ್ಪನಾ ಮಾತ್ರಂ ಕ್ರಿಯತೆ. ಪಾತ್ರಂ ನಾಮ ನಟಾದ್ ಅತಿರಿಕ್ತಂ ನ ಅತಿಶಯೇನ ಕಿಮಪಿ ನಾಸ್ತಿ. ಪಾತ್ರೆ ಅಂತರ್ಭವತ್ಯೇವ, ವಿಲೀನೋ ಭವತಿ. ಕೇವಲಂ ವಾಂಗ್ಮಾತ್ರೇಣ ಉಚ್ಯತೆ. ತಥಾ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ ತತ್ಸತ್. ವಾಚಾರಂಭಣ ಅಂದರೆ ಗೊತ್ತಾಯ್ತಲ್ಲ ಇದು.